स्वागतं शुभस्वागतं सर्वेभ्यः छात्रेभ्यः सप्तमकक्षायाः रुचिरा पाठ्यपुस्तके त्रयोदशः पाठः अमृतं संस्कृतम्। Welcome to the online classes. 7th class Ruchira Sanskrit textbook. We are studying 13th lesson Amritam Sanskritam. Let us read the lesson first, then understand it thoroughly. विश्वस्य उपलब्धासु भाषासु संस्कृतभाषा प्राचीनतमा भाषा अस्ति। भाषेयम् अनेकेषां भाषाणां जननी मता। प्राचीनयोः ज्ञानविज्ञानयोः निधिः अस्यां सुरक्षितः। संस्कृतस्य महत्त्वविषये केनापि कथितं। भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा। इयं भाषा अतीव वैज्ञानिकी। केचन कथयन्ति यत् संस्कृतमेव सङ्गणकस्य कृते सर्वोत्तमा भाषा। अस्याः वाङ्मयं वेदैः पुराणैः नीतिशास्त्रैः चिकित्साशास्त्रादिभिश्च समृद्धमस्ति। कालिदासादीनां विश्वकवीनां काव्यसौन्दर्यम् अनुपमम्। कौटिल्यरचितम् अर्थशास्त्रं जगति प्रसिद्धमस्ति। गणितशास्त्रे शून्यस्य प्रतिपादनं सर्वप्रथमम् आर्यभटः अकरोत्। चिकित्साशास्त्रे चरकसुश्रुतयोः योगदानं विश्वप्रसिद्धम्। संस्कृते यानि अन्यानि शास्त्राणि विद्यन्ते तेषु वास्तुशास्त्रं, रसायनशास्त्रं, खगोलविज्ञानं, ज्योतिषशास्त्रं, विमानशास्त्रम् इत्यादीनि उल्लेखनीयानि। संस्कृते विद्यमानाः सूक्तयः अभ्युदयाय प्रेरयन्ति। यथा सत्यमेव जयते, वसुधैव कुटुम्बकं, विद्ययामृतमश्नुते, योगः कर्मसु कौशलम् इत्यादयः। सर्वभूतेषु आत्मवत् व्यवहारं कर्तुं संस्कृतभाषा सम्यक् शिक्षयति। केचन कथयन्ति यत् संस्कृतभाषायां केवलं धार्मिकं साहित्यं वर्तते। एषा धारणा समीचीना नास्ति। संस्कृतग्रन्थेषु मानवजीवनाय विविधाः विषयाः समाविष्टाः सन्ति। महापुरुषाणां मतिः, उत्तमजनानां धृतिः, सामान्यजनानां जीवनपद्धतिः च वर्णिताः सन्ति। अतः अस्माभिः संस्कृतम् अवश्यमेव पठनीयम्। येन मनुष्यस्य समाजस्य च परिष्कारः भवेत्। उक्तञ्च अमृतं संस्कृतं मित्र, सरसं सरलं वचः, भाषासु महनीयं यत् ज्ञानविज्ञानपोषकम्। एवम् अस्माभिः पाठः पठितः अस्ति। प्रथमः अनुच्छेदः अस्माभिः पठितः। द्वितीय अनुच्छेदस्य अद्य व्याकरणांशान् पश्यामः। प्रथमं तावत् व्याकरणांशाः। इयं भाषा इति विशेषणम् अत्र विशेषणम् इयं दिस् लैङ्ग्वेज् अतीव वैज्ञानिकी, विज्ञानसम्बन्धिनी वैज्ञानिकी। केचन कथयन्ति यत् संस्कृतमेव, अत्र पश्यन्तु संयोगः, संस्कृतम् अधिकम् एव संस्कृतमेव सङ्गणकस्य कृते सर्वोत्तमा भाषा। सर्वोत्तमा अत्र गुणसन्धिः। सूर्य अधिकम् उदयः, सूर्योदयः, पर अधिकम् उपकारः, परोपकारः इतिवत् अत्र सर्वोत्तमा, सर्व अधिकम् उत्तमा, सर्वोत्तमा गुणसन्धिः। अस्याः वाङ्मयं नाम साहित्यं वेदैः पुराणैः नीतिशास्त्रैः चिकित्साशास्त्रादिभिः च समृद्धम् अस्ति। यथा संस्कृतमेव अत्र संयोगः, समृद्धमस्ति अत्रापि संयोगः। समृद्धम् अधिकम् अस्ति, समृद्धमस्ति, संयोगः। I hope you are clear about the difference between samyoga and sandhi. Samyoga is joining of the vyanjana and swara, whereas sandhi is joining of the swara plus swara or vyanjana with swara.
क्लियर्? एवं कालिदासादीनाम् अत्र पुनः सवर्णदीर्घसन्धिः कालिदास आदीनाम् अ प्लस् आ भवति सवर्णदीर्घसन्धिः कालिदास अधिकम् आदीनां कालिदासादीनां विश्वकवीनां काव्यसौन्दर्यम् अनुपमम् अनकम्पेरेबल यू कैनॉट कंपेयर कौटिल्यरचितम् अर्थशास्त्रं जगति प्रसिद्धमस्ति अत्रापि समृद्धमस्ति प्रसिद्धमस्ति अत्रापि संयोगः प्रसिद्धम् अधिकम् अस्ति प्रसिद्धमस्ति गणितशास्त्रे शून्यस्य प्रतिपादनं सर्वप्रथमम् आर्यभट्टः अकरोत् कृ धातोः लङ् लकारः करोति इत्यस्य अकरोत् चिकित्साशास्त्रे चरकसुश्रुतयोः योगदानं विश्वप्रसिद्धम् संस्कृते यानि अन्यानि शास्त्राणि विद्यन्ते इस् ए आत्मनेपदी धातु जस्ट लाइक यू हैव स्टडीड पट धातु इज परस्मैपदी धातु it runs like patati patatah patanti there is another set of dhatus they are called atmanepadi dhatus they run like vidyate vidyete vidyante वर्धते वर्धेते वर्धन्ते क्षीयते क्षीयेते क्षीयन्ते this is another set of dhatus you have to study this also correctly तेषु वास्तुशास्त्रं रसायनशास्त्रं खगोलविज्ञानं ज्योतिषशास्त्रं विमानशास्त्रम् इत्यादीनि see here यण् संधि इत्यादीनि इत्यत्र यण् संधिः अस्ति इति अधिकम् आदीनि इति अधिकम् आदीनि इत्यादीनि ई is becoming या प्रति अधिकम् उपकारः प्रत्युपकारः प्रीति अधिकम् आदरः प्रीत्यादरः एवं अत्र इत्यादीनि इति अधिकम् आदीनि इत्यादीनि यण् संधिः भवति संस्कृते विद्यमानाः सूक्तयः अभ्युदयाय प्रेरयन्ति यथा सत्यमेव जयते वसुधैव कुटुम्बकं विद्ययामृतमश्नुते योगः कर्मसु कौशलम् इत्यादयः सर्वभूतेषु आत्मवत् व्यवहारं कर्तुं संस्कृतभाषा सम्यक् शिक्षयति संस्कृते विद्यमानाः सूक्तयः the good sayings सूक्तिः सूक्ति सूक्तयः इकारान्त स्त्रीलिङ्गे अस्ति सुभाषितानि सूक्तयः इत्यस्य पर्यायपदं सुभाषितानि संस्कृते विद्यमानाः सूक्तयः the good sayings in the Sanskrit अभ्युदयाय प्रेरयन्ति अभ्युदयाय progress always they inspire to progress the subhashitani the good sayings in Sanskrit always inspire you prerayanti means inspire you abhyudayayam for your progress yatha some examples are satyameva jayate so which tells that truth alone wins finally it is the win of the truth that's why we have to learn to be very truthful satyameva jayate tells us that truth wins always so that's why we should be very truthful vasudhaiva kutumbakam vasudha nama bhumi prithvi eva only kutumbakam the entire world is like one family now we are telling no universal brotherhood so like that after the evolution of software we feel that entire world has become so small everybody is very near that's why this broad mindedness we get it from vasudhaiva kutumbakam that is we have to live with everybody we have to progress with everybody together we progress vidyaya amrutam ashnute vidyaya amrutam ashnute it is only by the knowledge you can attain the supreme
So that's why the most important thing in the life is the education. Knowledge is power. What we say. Yoga karmasu kaushalam. Yoga. Yoga means what? Karmasu kaushalam. It is the skill in doing the things. Yoga means skill in doing things. These are all the famous sayings which are taken from Sanskrit. You can find them always. सर्वभूतेषु आत्मवत् व्यवहारं कर्तुं संस्कृतभाषा सम्यक् शिक्षयति. So Sanskrit teaches us that sarvabhuteshu, in all the people, atmavat vyavaharam kartum. You have to feel as you feel for yourself, you have to feel for everybody. Empathy. Empathy, that is taught in Sanskrit. Empathy is a great human quality. Everybody must have. Unfortunately, many will not have. That too, being in NCC. In NCC also we teach personality development. Empathy is a great thing to be adopted. Like that, इदानीम् अस्मिन् अनुच्छेदे व्याकरणांशान् पश्यामः. सूक्तयः बहुवचने अस्ति. सूक्तिः सूक्ति सूक्तयः. अभ्युदयाय पश्यन्तु, अत्र यण् सन्धिः अस्ति. अभि अधिकम् उदयाय, अभ्युदयाय. अभि प्लस उदयाय, अभ्युदयाय, यण् सन्धिः. सत्यमेव संयोगः. सत्यम अधिकम एव सत्यमेव. जयते, as I told you again, this is atmanepadi dhatu. Just like vardhate, vardhete, vardhante, like this. Jayate, jayete, jayante. Iti. Vasudhaiva वृद्धि संधि. वसुधा अधिकम एव वसुधैव. एकैकम, एक अधिकम एकम, एकैकम. राष्ट्रैक्यम, राष्ट्र अधिकम ऐक्यम, राष्ट्रैक्यम. So this is वृद्धि संधि. विद्यया, whenever you find this S symbol, na, this is called avagraha chinham. So this S means A. Generally, we don't write any swaras in between in the Sanskrit as we write in the Hindi. So that's why this prashlesha athava avagraha chinha is taken. So whenever this find this S, this is called A. Vidyaya amrutam ashnute. Here also samyoga is there. Amrutam adhikam ashnute. Amrutam ashnute. Ityadayaha. See here once again yan sandhi. Iti adhikam adayaha. Ityadayaha end sandhi. Kartum. Kru adhikam tumun pratyaya. Kru adhikam tumun pratyaya. Kartum. Kru iti dhatu. Karoti kuruta kuruvanti. Kartum, to do. Kru adhikam tuman. Samyak, well. Samyak means very well. So शिक्षयति बोधयति. एवं भवन्तः श्रद्धया पठन्तु, गृहे एव तिष्ठन्तु, सम्यक् एतस्य अध्ययनं कुर्वन्तु. धन्यवादाः. भवतु शुभदिनं. भवतु